मध्ये ध्यानं वेदां नेदिने देवी येन शिवेन जगत्प्रजा एवस्मे विशालाक्षे तस्यायाम् आनन्दये देवेदस्य प्रतिष्ठापकं शुभे वैष्णे नयामि समर्पणमवाहयामि अजयमावाहयामि नैतिन्येवमाहिरमासन पूर्वे दृढध्यानम् आयात भगवान् राजा तद्विष्णुवाहनः वैनदेव महावीर्यः काशगोग्निसमर्तुवः स्वागतं दक्षिणाचार्य सर्वाचार्य विष्णुकर्मणे इंद्रजालां धरिष्ठाय विष्णुनाथपदे जरे हनुमन्ता भवदेत सर्वभद्रप्रियां पदे जयं सर्वमनज्ञाने गुह्यरामिकमोङ्गीयः सुरदारकन्दयज्ञयकं सोमोकमास्ते धर्मद्वहन्नः विश्वनावतासदैनं गरुडं ध्यायामि गरुडमावाहयामि भक्तिराजमावाहयामि सुवर्णक्षमावाहयामि कृतादिमतिमावाहयामि गरुडाय नमः इदमासनं नैतिने चक्रस्यध्यानम् अयात भगवान् चक्र सर्वसम्मानवर्तकः सर्वशत्रुघ्नावासतीति वीर्यवान् षोडशास्त्रं षोडचक्रं चक्रं धृतिधारिणं चक्रं नराभिर्वन्दे सहस्राहसमन्वितं भूमान् लोके भुवनस्य गौस्तावमिषं च परामराश्च पूर्वजैज्ञोदगतं कृतेन चक्रं ध्यायामि चक्रमावाहयामि सुदर्शनमावाहयामि सहस्रविदमावाहयामि अमतायमावाहयामि चक्राय नमः इदमासनं पश्चिमे पञ्चीशस्य ध्यानम् आयात भगवान् दिव्य आयामि भूतनायकमावाहयामि नन्दीराय नमः इदमासनम् उत्तरे शान्तस्य ध्यानम् आयात भगवान् दिव्य शान्त शान्तोदनप्रियः सर्वैक सर्वपदानां सर्वदा सर्वदोपरः सख्येन विदुर्वागुं संस्कृतसमन्वितं गीतां परमं देवं दक्षिणामुखमस्तके श्रीशां श्रीशोणदानमादिः यामे दृष्टां ददातु विचक्षणं ध्यायामि विचक्षणमावाहयामि शान्तमावाहयामि हरमावाहयामि शान्ताय नमः इदमासनम् ऐशान्ये गणिते शेषस्य ध्यानं हेमापं वीतवसृङ्गाधुजं पद्मधारिणं शरणकरुणिकामलिं केशन्दं दक्षिणामुखं सप्तदेवाभिनयजस्तं सागरद्विवाहनम् अनन्तं सर्वनामकामलिपं हरनेकरि नामादिकरवीन्द्यान् ध्यात्वा देवं समर्पयेत् षण्मानि सत्तां तपसो जयतां वयमृत्येमतयेमताय शेषं ध्यायामि शेषमावाहयामि सहस्रद्विषमावाहयामि अनन्तमावाहयामि नागराजमावाहयामि केशाय नमः इदमासनं नेदिन्याय अवकृताभ्यो नमः इदमासनं दम्पतिदेवतादेवस्नानदेवतादेवतादेव यदि पुरुषाभ्यो नमः धूपमाग्रापयामि नेदिन्याय अवकृताभ्यो नमः प्रत्यक्षदीपं दर्शयामि नेदिन्याय अवकृताभ्यो नमः नीलापकः कदलीफलताम्बूलं वेदयामि ओमिर्भौम्नान्द्योरिणान्तरिक्षं नयित्वा उपस्थे ते यज्ञमन्नादमन्नाध्यायादते आयङ्गो दृश्यरक्रमे दतनं मातरं पुनः पितरं च प्रिययजस्वः